एनं देवता देवतैनमेनं देवतेज्यमानेज्यमाना देवतैनमेनं देवतेज्यमाना देवतेज्यमानेज्यमाना देवता देवतेज्यमाना भूत्यै भूत्या इज्यमाना देवता देवतेज्यमाना भूत्यै इज्यमाना भूत्यै भूत्या इज्यमानेज्यमाना भूत्या इन्ध इन्धे भूत्या इज्यमानेज्यमाना भूत्या इन्धे भूत्या इन्ध इन्धे भूत्यै भूत्या इन्धे वसीयान् वसीयानिन्धे भूत्यै भूत्या इन्धे वसीयान् इन्धे वसीयान् वसीयानिन्ध इन्धे वसीयान् भवति भवति वसीयानिन्ध इन्धे वसीयान् भवति वसीयान् भवति भवति वसीयान् वसीयान् भवति संवत्सरस्य संवत्सरस्य भवति वसीयान् वसीयान् भवति संवत्सरस्य भवति संवत्सरस्य संवत्सरस्य भवति भवति संवत्सरस्य परस्तात् परस्तात् संवत्सरस्य भवति भवति संवत्सरस्य परस्तात् संवत्सरस्य परस्तात् परस्तात् संवत्सरस्य संवत्सरस्य परस्तादग्नये परस्तात् संवत्सरस्य संवत्सरस्य परस्तादग्नये संवत्सरस्येति संवत्सरस्य परस्तादग्नये परस्तात् परस्तादग्नये व्रतपतये व्रतपतये परस्तात् परस्तादग्नये व्रतपतये अग्नये व्रतपतये व्रतपतये ज्ञये व्रतपतये पुरोडाशं पुरोडाशं व्रतपतये ज्ञये व्रतपतये पुरोडाशं व्रतपतये पुरोडाशं पुरोडाशं व्रतपतये व्रतपतये पुरोडाशमष्टाकपालमष्टाकपालं पुरोडाशं व्रतपतये व्रतपतये पुरोडाशमष्टाकपालं व्रतपतय इति व्रता पतये पुरोडाशमष्टाकपालमष्टाकपालं पुरोडाशं पुरोडाशमष्टाकपालं निर्निरष्टाकपालं पुरोडाशं पुरोडाशमष्टाकपालं अष्टाकपालं निर्निरष्टाकपालमष्टाकपालं निर्वपेद्वपेन्निरष्टाकपालमष्टाकपालं निर्वपेत् अष्टाकपालमित्यष्टाकपालं निर्वपेद्वपेन्निर्निर्वपेत् संवत्सरगो संवत्सरं वपेन्निर्निर्वपेत् संवत्सरं वपेत् संवत्सरगो संवत्सरं वपेद्वपेत् संवत्सरमेवैव संवत्सरं वपेद्वपेत् संवत्सरमेव संवत्सरमेवैव संवत्सरगो संवत्सरमेवैनमेनमेव संवत्सरगो संवत्सरमेवैनं संवत्सरमिति संवत्सरम् एवैनमेनमेवैवैनं वृत्रं वृत्रमेनमेवैवैनं वृत्रम् एनं वृत्रं वृत्रमेनमेनं वृत्रं जग्निवागोऽसं जग्निवागोऽसं वृत्रमेनमेनं वृत्रं जग्निवागोऽसं वृत्रं जग्निवागोऽसं जग्निवागोऽसं वृत्रं वृत्रं जग्निवागोऽसमग्निरग्निर्जग्निवागोऽसं वृत्रं वृत्रं जग्निवागोऽसमग्निः जग्निवागोऽसमग्निरग्निर्जग्निवागोऽसं जग्निवागोऽसमग्निर्व्रतपतिर्व्रतपतिरग्निर्जग्निवागोऽसं जग्निवागोऽसमग्निर्व्रतपतिः अग्निर्व्रतपतिर्व्रतपतिरग्निरग्निर्व्रतपतिर्व्रतं व्रतं व्रतपतिरग्निरग्निर्व्रतपतिर्व्रतं व्रतपतिर्व्रतं व्रतं व्रतपतिर्व्रतपतिर्व्रतमा व्रतं व्रतपतिर्व्रतपतिर्व्रतमा व्रतपतिरिति व्रता पतिः व्रतमा व्रतं व्रतमालम्भयति लम्भयत्या व्रतं व्रतमालम्भयति आलम्भयति लम्भयत्यालम्भयति ततस्ततो लम्भयत्यालम्भयति ततः लम्भयति ततस्ततो लम्भयति लम्भयति ततोऽद्यति ततो लम्भयति लम्भयति ततोऽधि ततोऽद्यति ततस्ततोऽधिकामं काममधितततोऽधिकामम् अधिकामं काममद्यधिकामय्यजेत यजेत काममद्यधिकामय्यजेत कामय्यजेत यजेत कामं कामय्यजेत यजेतेति यजेत इमे श्रिये पद्महस्ते सुगन्धे वक्षस्थलैः पुण्यसुजायमानैः प्रमोदमानैरभिमन्यमानैः पुत्रैः पौत्रैः श्रीवर्धतां दीर्घमायुः।